साधनः वृषाही वृषभो विष्णुर्वृषपर्वाक्षो वर्धनो वर्धमानश्च विविक्तस्मृतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपस्यपि विष्टः प्रकाशनः ओजस्तेजोजुचिधरः प्रकाशात्मा प्रतापनः गन्धस्पष्टाक्षरो मन्त्रश्चन्द्रास्करद्युतिः अमृतांशोद्भवो भानुस्य बिन्दुसुरेश्वरः औषधं जगतस्येतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामपुत्रान्तः कामः कामप्रदः युगादिं युगावत्तो महाशनः अदृश्यो एकरूपस्य सहस्रजिदनमन्तजितुं विश्वो विशिष्टसृष्टिशोक्षः क्रोधः क्रोधकृत्कर्ता विश्ववाहुर्महीधरः अच्युतप्रजितप्राणः प्राणो वासवाच्यः अपाम्याक्षरमन्मजन्मशरीरमृदु महद्विरुद्धो ब्राह्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवास्तमिति जयः ऋक्षरो रोहितो माधो हेतुर्दामोदरस्तः महिन्द्रो महाभागो वेगवान् विदासनः